ॐ श्रीपरमात्मने नमः ॐ पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते श्रीमद्भगवद्गीते मोदलनय अध्याय अर्जुनविषादयोग धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः मामकाः पाण्डवश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढम् दुर्योधनस्तदा आचार्यमुपसङ्गम्या राजावचनमब्रवीत् पश्यैताम् पाण्डुपुत्राणामाचार्या महतीम् छमुम् व्यूढाम् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरामहेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्ट्वा काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युद्धामनुश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व महारताः अस्माकम् तु विशिष्टा ये तान् निबोध नायका मम सैन्यस्य सङ्घार्तम् तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च अन्ये चाबहव शूर मतर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभि भी रक्षितम् पर्याप्तम् त्रिदमेतेषाम् अभिरक्षितम् भी अयनेषु च सर्वेषु यतबागामवस्थिताः भीष्ममेवाभिरक्षन्तु भी भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योच्चैः शङ्कौ दद्मौ प्रतापवान् ततः शङ्काश्च भेर्यश्च पणवानक गोमुकाः सहसैवाहन्यता सशब्दस्तु मुलोऽभवत् ततश्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्कौ प्रदद्मतुः पाञ्चजन्यम् ऋषी केशो देवदत्तम् धनञ्जयः पौण्ढ्रम् दग्नो महाशङ्कम् भीमकर्मा वृकोदरः अनन्तविजयम् राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुगोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः प्रतिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोदात्तराष्ट्राणाम् हृदयानी व्यदारयत् नभश्च पृथिविं चैव तुमुलो व्युनुनादयन् अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषि केशं तदा वाक्यमिदमाहामहीपती महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मे अच्युत यावदेता निरीक्षेऽहं योधुकामानवस्थितान् कैर्मया सह योधव्यमस्मिन् रणसमुद्यमे योत्समानानवेक्ष्येऽहं य एतेऽत्र समागताः धार्थराष्ट्रस्य दुर्बुद्धे युद्धे प्रिय चिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषी केशो गूडाकेशेन भारत सेनयोर्भयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणा प्रमुखतः सर्वेषाम् च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति तत्र पश्यत्स्ति तान् पार्थः पितृनातापितामहान् आचार्यन्मातुलान् भ्रातृन्पुत्रान् पौत्रान् स श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्षस्य कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विशीदनीदमब्रवीत् अर्जुन उवाच दृष्वेमम् स्वजनम् कृष्णा युयुत्सम् समुपस्थितम् सीदन्ति मम गात्राणि मुखम् च परिशुष्यते वेपतुश्च वे शरीरे मे रोमहर्षश्च त्वक्च्चैवापरिदह्यते न च शक्नोम्य वस्तातुम् भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनामाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किम् भोगैर्जीवितेन वा येषमर्थे काङ्क्षितं नो राज्यं भोगासुखानि च त इमेवस्थिता युद्धे प्राणास्त्यक्त्वा धनानि च आचार्यः पितरः पुत्रास्तथैव च पितामहाः मातुला श्वशुरा पौत्रा श्याल्यासम्बन्धिनस्तता मिच्छामि घतोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतोः किं नु महीकृते निह, निहत्यधार्तराष्ट्रान्नः का प्रीतिस्याजनार्दन पापमेवाश्रयेदस्मान् तन ततायिनः तस्मानहार तस्मान वयम् हन्तुम् दात्तराश्चान् स्वभान्धवान् स्वजनम् हि हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मानि वर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्बीजनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्नं भवत्युत अधर्माभिभवात्कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वाष्णेर्य वाष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरोहेषां लुप्तपिण्डोदकक्रियाः दोषेरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्स्याद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यूनुशुश्रु शुश्रुम शुष्व, अहो बतमहत्पापं कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारमशस्त्रं शस्त्रपाणयः दातराष्ट्रहरणे हन्युस्तने क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वा अर्जुनः सङ्ख्ये रथोपस्तौपाविशत् विसृज्या स चापम् चापं शोकसंविघ्नमानसः इति भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः